मनोहरोजित क्रोधो विरबाहु विदारणः स्वापन स्वशो व्यापी नैकात्मानेक कर्म कृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसच्चरमक्षरः अविख्याता सहस्रांशो विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्थः सिंहो मुद्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मो त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मोहिनीपतिः त्रिपदस्तीदशाध्यक्षो महाशृंग कृतान्तकृत महावराहो गोविन्दः सुषेण कनकाङ्गदिः गुह्यो गविरोगहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजित कृष्ण दृढ संकर्षणाच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य स्वैष्णुर्गति सत्तमः सुदनवाखण्ड परशुर दारुणो द्रविणप्रदः दिवस्पृष्टदानन्दो वाचस्पतिर्योनिजः ब्रह्मणो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरकः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्ण पूरयिता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः उता वासो वासुदेव सर्वासु निलयो नलः दर्पा विषमशून्यो धृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकध्रुव सुमेधा मेधजो धन्य सत्यमेधा धराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नेकशंभोमा जे व्यक्ति सत्यनारायण ભગવાનની દત્તકથા કરશે તેના ઘરે સુખ શાંતિ સમૃદ્ધિ અને હંમેશના માટે બનેલું રહેશે જો આપ ઈચ્છો તો આપ અમોને એવા આશીર્વાદ આપજો એવી પ્રાર્થના કરી જાજો હરિ ઓમ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघमय अक्षतां पुष्पाणिं समर्पयामि मनની અંદર જે કાય મનોરથ હોય આજે લગ્નની વર્ષગાંઠ હોય તો ભગવાન પાસે આશીર્વાદ માંગવાના છે અમારું દાંપત્ય જીવન હર હંમેશના માટે કાયમને માટે સુખરૂપ રહે એવા અમારા ઉપર આશીર્વાદ બનાવેલા રાખજો ભગવાનને અર્પણ કરજો देवताभिवंदनम हाथ जोड़ी माथुं नमावी नमस्कार करी जाओ ज्यां तुमने नमः शब्द संभळाय त्यां माथुं नमावी नमस्कार करवाना ओम श्रीमन महागणाधिपतये नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः स्थानदेवताभ्यो नमः वाणी हिरण्यगर्भाभ्यां नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः सती पुरन्दराभ्यां नमः ओम अथ शांति पाठ मंत्रेण इति सर्वारिष्ट सुशांतिर्भवतु तेन कार्येण शांति ओम महत्यो शांतिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहते ततो अभयं कुरु कर्तूरलवनं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज तनो हरि पाणीनी चमची भरी थाळीની ફરતે પ્રદક્ષિણા કરો મનની અંદર ભગવાનની પ્રાર્થના કરવાની જાણતા અજાણતા કોઈ પણ પ્રકારના પાપ થયા હોય તો એ પાપ મટે એવી અમારા પર કૃપા કરી જાજો યાનિકાની ચ પાપાની
જ્ઞાતા જ્ઞાતર્કૃતાનિ ચ તાનિ સર્વાણિ નશ્યન્તુ પ્રદક્ષિણાં જય જય ગોળમંત્રાણિ દેવતાભિવંદનાર્થે સ્વ આત્મકલ્યાણ વંદનમ આત્માભિવંદનાર્થે આત્માભિવંદનમ બધાના વિદ્યાર્થી લઈ લે. મહારાજને પ્રશ્ન કર્યો કે